विमान प्रतिमांचापि मयेन सुकृतं सभां पांडवानां उपहृतां सदृष्ट्वा पर्यतप्यत यथा वह सीताश्चासीत् प्रस्कन्दन्निवत् संभ्रमात् प्रत्यक्षं वासुदेवस्य भीमेनानभिजातवत् सभोगान् विविधान् भुञ्जान् रत्नानि विविधानि च कथितो धृतराष्ट्रस्य विवर्णो हरिणः कृशः अन्वजानान् ततोद्युतं धृतराष्ट्रसुतप्रियः तच्छ्रुत्वा वासुदेवस्य कोपः समभवन् महान् नातिप्रीतमनाश्चासीत् विवादांश्चान्वमोदत युतादिनयान् घोरान् प्रवृद्धांश्चाप्युपैक्षत निरस्य विदुरं द्रोणं भीष्मं शारद्वतं कृपं विग्रहे तुमुले तस्मिन् नहन् क्षत्रं परस्परं जयत्सु पाण्डुपुत्रेषु श्रुत्वा सुमहदप्रियं दुर्योधनमतं ज्ञात्वा कर्णस्य शकुनेस्तथा धृतराष्ट्रश्चिरं ध्यात्वा संजयं वाक्यमब्रवीत् शृणु संजय मे सर्वं न मे सूयितुमर्हसि श्रुतवानसि मेधावी बुद्धिमान् प्रज्ञसम्मतः न विग्रहे मम मतिर्न च प्रिये कुरुक्षये न मे विशेषः पुत्रेषु स्वेषु पाण्डुसूतेषु च रुद्धं मामभ्यसूयन्ति पुत्रामन्युपरायणाः अहं त्वचक्षुः कार्पण्यात् पुत्रप्रीत्या सहामि तत् मुह्यन्तञ्चानुमुह्यामि दुर्योधनमचेतनम् राजसूये श्रियं दृष्ट्वा पाण्डवस्य मन्हौजसः तच्चावहसनं प्राप्य सभारोहणदर्शने अमर्षितः स्वयं जेतुम् अशक्तः पांडवान् रणे निरुत्साहश्च संप्राप्तुं श्रियमक्षयितो